ओम श्री गुरुभ्यो नमः हरिः ओम आगमार्थं तु देवानाङ्गमनार्थं तु रक्षतां गुरुहिंतारवन्तं देवताक्ष्महरलाञ्छनम् एष रक्षो हर श्रीमान् सर्वासुरविनाशनः अनेन घण्टामद्भक्तवादयेत्तां मनोहरं देहो देवालयः प्रोक्तो देवो देवसदाशिवः यजेरज्ञाननिर्माल्यं सोऽहं भावेन पूजयेत् उत्सप्तोज्ज्वलकाञ्जनेन रचितं तुङ्गाङ्गरङ्गस्थलं शुद्धस्फाटिकवित्तिका विलसते स्तम्भैः द्वारीश्चामरवर्तनालङ्कृते शोभामही मन्दिरैः चित्रान्यैरभिचित्रसङ्गतवरी प्रोद्भासते स्वस्तिकैः मुक्ताजालविलम्ब्रमण्डपयुतैर्दिनेष्टसोपानकैः नानारत्नविलम्बितेष्टकलशैरत्तन्तरोभावकं माणिक्योज्ज्वलदीपते प्रजते लक्ष्मीविलासात्रं ध्यायेन्मण्डपवत्तनेषु कलशे एव विदं साधकः मण्डपं ध्यात्वा द्वारपालकपूजां करिष्ये ओम पूर्वद्वारे द्वारश्रीमाधात्रेर्मविधात्रेर्मः दक्षिणद्वारे द्वारश्रीमातन्दार्मः पश्चिमद्वारे द्वारश्रीमाध्वजाजनमः विजयानमः उत्तरद्वारे द्वारश्रीमहाशङ्खनिधये नमः पुष्पनिधये नमः द्वारपालकपूजां समर्पयामि ओम ह्रीं परमात्माद्विषेणगुरुपारम्यक्रमेण स्वगुरुपादां भुजं व्याप्तां प्रणौमि आसनमन्त्रस्य पृथिव्याः मेरुपृष्ठऋषिः सुतलं छन्दः कुर्मोर्यदा आधारशक्तिगमनासनाय नमः रक्षुत्वया ददा लोकादेवित्वमुष्णाः ददा सुन्दधायमान् देवी पवित्रं गुरुरासनं कूर्महासनाय नमः अपसर्पन्तु ते भूता ये भूता भूमि संस्थिताः ये भूता विघ्नकर्तारस्ते रश्मिर्वाद्रा तीक्ष्णदमष्ट्रमहाकाया कृपान्तरहरोपः भैरवाय वस्तुभ्यं प्रज्ञानं धातुमर्हसि अपक्रामन्तु भूताद्या सर्वे ते भूमिभारकाः सर्वेषां विरोधेन ब्रह्मकर्मसमारभे ॐ शं लं लं यं मस्त्राय भर ओम गुरुभ्यो नमः गंगणवरदे दुर्गाजीवाख्यं क्षेत्रमाला नमः सरस्वती मापं परमात्मने वा नमस्य परब्रह्मर्षिः देवी गायत्री छन्दः परब्रह्म परमात्मा लीला प्राणायामेन योगः ओम भूः ओम भुवः ओम स्वहं वञ्जनवन्तपः ओम सत्यम् ओम आपो ज्योतिरोम ब्रह्मभूर्भुवस्वरोम ओम नमो नारायणाय गंगाद्या सर्वतीर्थाः सन्निहिताः सन्तु श्रीगंगे श्रीभागीरथी तच्छञ्जोनामणि भयकारुण्यज्ञाय धातुं यज्ञपतये स्वस्तिरस्माद्ब्रह्मानुषेभ्यः ऊर्ध्वञ्जिगागभयशकं नोस्तिफले ॐ शान्तिः आत्मशरीरस्तुकलशात्मङ्गलिष्ये कलशस्य मुखे विष्णुकण्ठे रुद्रमाताः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणास्पाः चक्षुसागरागर्वे सप्तद्वीपावसुन्धराः ऋग्वेदोऽथ यजुर्वेदसामवेदोऽक्षतृमणः अङ्गैश्चसगिरासनवे कलहंसमानिताः अत्र गायत्री सावित्री शान्तिपुष्टिकरी तथा आजान्तु मम देहस्य ऋतुक्षेकारकाः सर्वे समुद्राश्रितस्तीर्थानि जलादाः गंगे जवने चैव गोदावरी सरस्वती नर्मदे सिन्धुकावेदे जले सन्निधिं कुरु कलशदेवताभ्यो नमः आवाहनादि षोडशोपचार पूजा समर्पयामि स्वदक्षिणदिग्भागे भूमौ चतुस्रमण्डलं कृत्वा व्यापकमण्डलाय नमः इति सम्पूज्य प्रक्षालितमाधारं शङ्खं निधाय ॐ इति प्रणवेन जलमापूर्य शङ्खाय नमः चक्राय नमः क्षुन्द्रही भव अमृती भवाशंकं चन्द्रार्कदैवत्यं मध्ये वरुणदेवता पृष्ठे प्रजापतिस्तत्राग्रे गंगा सरस्वती पाञ्चजन्याध्याय पद्मगर्भाय देवीः तन्नशङ्करोजाः पाञ्चजन्याध्याय पद्मगर्भाय देवीः तन्नशङ्करोजाः पाञ्चजन्याध्याय पद्मगर्भाय देवीः तन्नशङ्करोजाः त्रैलोक्यां यानि तीर्थानि वासुदेवस्राज्ञः शङ्खे तिष्ठन्द्राजेन्द्रा तस्मात् शङ्खं प्रबोधयेतुं पुरातनोत्तनाविदतिगर्भा देवानि नारीणां निहीर्यन्ते सहस्रदात्मना तेन पादाले पाञ्चजन्यनमोऽस्ते विनय्यान्ति पापानि हिमवद्भास्करोदये दर्शना देवशङ्कस्य किं पुनस्प्रसनैर्भवत्वारण्यं करेयुक्तां करेयुक्तवेष्मेस्नाविदोहितं तस्य पुण्यमनन्तकं शङ्करेर्थं कलशोदकेन निक्षिप्य देवस्य मूर्तिनस्तोक्ष्या पूजोपकरणं सम्प्रोक्ष्य आत्मानं प्रोक्ष्य शङ्खमध्ये सन्तोषं भ्रातं केशवोपरि अङ्गलग्नमनुष्याणां ब्रह्महत्यायुधं दहेत् आत्मने नमः अन्तरात्मने गौरवात्मने गन्धपुष्पाक्षरधूपदीपनैवेद्य नमस्कारात् सर्वोपचारपूजा समर्पयामि भूदीपदेवीरूपस्तुं कर्मसाक्षी विघ्नकृता यावत् कर्मसमाप्तिः स्यात् तावत् पुनस्तुतो भव दीपाधारन्द्राय नमः ॐ करिष्यमाणकर्मणः निर्विघ्नैर्वरपरिसमाप्त्यर्थं श्रीमहागणपतिप्रधानत्यर्थं महागणपतिपूजां करिष्ये हस्ते दूर्वाक्षरान् गृहीत्वा गणपतिं ध्यायेत् ॐ गणानां त्वा गणपतिं भवामहे कविं कवीरवंशवस्त्रं ज्येष्ठरान् ब्रह्मणां ब्रह्मणस्पदारसन्मन्मोदकसीधासनम् ओम भूर्भुवस्वरों श्रीं महागणाधीश्वरम् आवाहयामि आवाहितमहागणाधीश्वराय नमः नमशक्तिपूजां करिष्ये ओम देवराजी नमः ज्वालन्दी नमः नन्दाजी नमः भोगदाजी नमः कामरूपिण्ये नमः उग्राजी नमः तेजोवती नमः सत्यायै नमः विघ्ननाशिन्यै नमः नमशक्तिपूजां समर्पयामि ओम नमो भगवते सर्वभूतात्मने सकलगुणशक्तियुक्ताय
योगाय योगपद्मपीठात्मने नमः सुवर्णपीठं कल्पयामि स्वात्मसमस्तपतिं वामध्यगणनायक अरण्यामिव हव्याशं मूर्त्यामावाहयाम्यहम् ओम भूर्भुवस्वरों सशक्तिसाङ्गसायुधवाह सपरिवार सर्वालंकार पूजित श्रीमन्महागणपतये नमः त्रागच्छागच्छावाहिष्ये महागणपतिमावाहयामि आवाहितो भव स्वस्थापितो भव सन्निहितो भव निरुद्धो भव वंतो भव हृदयगणो भव व्याप्तो भव सुप्रन्नवरदो भव क्षमस्नातां निध्यङ्गुरु ओम एकदन्ताभ्यः कृण्डादिभिः तन्नो दन्तिप्रचोदयात् गणकर्षीरगायत्री छन्दः श्रीमहागणपतिर्देवता गां हृदयार्मगीं स्वाहा ओम शिखा विडगैङ्गवदाहं गों नेत्रवडगा अस्त्रागर भूर्भुवस्वरोमिति दिग्बन्धः ध्यानम् रक्तोक्ताङ्गरागां शुककुसुमैतसुन्दरश्चन्द्रमौलिः नेत्रैर्तस्विर्वामनगरजनो वीरपुरात्रासः हस्ताग्रकृतवाशाङ्कुशतरवरदो नागवक्त्रोऽखिभूषो देवः पद्मासनो भवतु नतसुरो भूतजय विघ्नराजः लं पृथिव्यात्मनेमगन्धमुप्यामि आकाशात्मनेमपुष्पमुप्यामि वायुवात्मने महादूपमुप्यामि ठमोर्धात्मने नैवेद्यमुप्यामि सोमात्मनेवाताम्बूलमुपयामि गन्धादि पंचोपचार्यं पूज्य सकलाराधनैश्वर्तनमस्तु द्वादशनामूलाङ्गरिष्ये ओम सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजगण्डकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः हालचन्द्राय नमः गजाननाय नमः महागणपतये नमः द्वादशनामपूजां समर्पयामि ओम ध्यानं समर्पयामि आवाहनं समर्पयामि पाद्यं समर्पयामि यज्ञं समर्पयामि आचमनीयं समर्पयामि स्नानं समर्पयामि वस्त्रं समर्पयामि गोपीतं समर्पयामि आवरणं समर्पयामि गन्धपुष्पाक्षतां समर्पयामि धूपमाघ्रापयामि ओम मनस्पतिरसोत्पन्नगन्धाढ्योरुगोत्रः आग्नेयस्रवदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि सात्वन्द्रवत्मन्युक्तमन्दिराय ज्योतिर्मया दीपं ग्रहाणदेवेशत्रिलोक्यतिमिरामः दीपं दर्शयामि नैवेद्यार्थे ओम तत्सवितुर्वरेण्यं भर्गो देवश्रीमिः धियो जो नः प्रचोदयात् प्रदीप्वा सत्यं त्वत्तेन परिषिञ्चामि महागणपतये नमः नैवेद्यार्थे इदं लाचकुटञ्च महानैवेद्यनिवेदयामि तत्सदवस्तु अमृतोपस्मरै स्वाहा ओम प्राणाय स्वाहा उपपानाय स्वाहा ज्ञानाय स्वाहा दानाय स्वाहा अपानाय स्वाहा ओम ब्रह्मणे स्वाहा कृपया वृक्षिरामध्यवर्तमानं समर्पयामि समर्पिता लाचकुटञ्च महानैवेद्यं वितर्पयामि तृप्तिरस्तु ओम क्षेत्रस्यादिविधं प्रार्थयेत् ओम क्षेत्रस्य प्रतिनामजगं हितेन विधावि कामश्वं बोषयत्वासनोडादिषुषेः क्षेत्रमानः नमः वास्तोष्पदे प्रजानीष्मान् स्वामीशोरमीवोभानः यत्त्वेव हे प्रतिदन्दोजरस्व षण्ण एधिपदे सन्तशुप्रे अमीवहावास्तोष्पदे विष्मारूपाण्याभिषन् सखा सुषेव एदिनः गणपतिक्षेत्रवालवास्तोष्पदिभ्यां नमः प्रार्थयामि नमस्करोमि ओम सुमुखश्चैकरन्दश्चाकविलो गजगण्डकः लम्बोदरश्चविगणो विघ्नाधिपः धूम्रकेतुर्गणाध्यक्षपालचन्द्रोगजाननः द्वादशैतानि नामानि पठेषु विद्यारम्भे विवाहे प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य निराजते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तरे ओम स्वस्ति श्रीकृष्णकृष्णाद्य भगवतो महापुरुषस्य वासुदेवस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैव सुतमनन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे प्रवर्तते यतीशनावधेयस्य वृश्चिकराशोजातस्य नागभूषणरेड्डिनावधेयस्य
अनुराधानक्षत्रे वृश्चिकराशोजातस्य आदर्शगौडनामधेयस्य शुभनक्षत्रे शुभराशोजातस्य राघवेन्द्रनामधेयस्य शुभनक्षत्रे शुभराशोजातस्य पूजा रक्षले नाम्याः स्वातिनक्षत्रे तुलाराशोजातायाः बसय्य अंबिकोपनामधेयस्य शुभनक्षत्रे शुभराशोजातस्य पूर्णिमा नाम्न्याः स्वातिनक्षत्रे तुलाराशोजातस्य क्षीरसागरनामधेयस्य शुभनक्षत्रे शुभराशोजातस्य केशवमूर्तिनामधेयस्य पुनर्वसुनक्षत्रे मिथुनराशोजातस्य रूपानाम्न्याः स्वातिनक्षत्रे तुलाराशोजातस्य यशस्नामधेयस्य ज्येष्ठानक्षत्रे वृश्चिकराशोजातस्य विजयकुमारनामधेयस्य शुभनक्षत्रे शुभराशोजातस्य सिद्धराजुनामधेयस्य शतविधानक्षत्रे कुम्भराशोजातस्य मिलन HP नामधेयस्य रोहिणीनक्षत्रे वृषभराशोजातस्य पावनीनाम्न्याः उत्तरानक्षत्रे कन्याराशोजातायाः शशाङ्कनामधेयस्य श्रवणानक्षत्रे मकरराशोजातस्य प्रवीण कोलेकरनामधेयस्य ज्येष्ठानक्षत्रे वृश्चिकराशोजातस्य कृष्णमूर्तिनामधेयस्य विशाखानक्षत्रे वृश्चिकराशोजातस्य भूमिका डीगौडनामधेयस्य उत्तराषाढानक्षत्रे मकरराशोजातस्य गिरीशनामधेयस्य आश्लेषानक्षत्रे कर्काटकराशोजातस्य लोकेशनामधेयस्य भरणीनक्षत्रे मेषराशोजातस्य नारायणस्वामीनाम्न्याः नामधेयस्य अनुराधानक्षत्रे वृश्चिकराशोजातस्य भरतम्मानाम्न्याः मूलानक्षत्रे धनुराशोजातस्य श्रुतिनाम्न्याः उब्बानक्षत्रे सिंहराशोजातायाः दर्शन नामधेयस्य मीनराशोजातस्य कृतिकानाम्न्याः कृतिकानक्षत्रे मेषराशोजातायाः अन्नप्पनामधेयस्य पुनर्वसुनक्षत्रे कर्काटकनाशोजातस्य मञ्जुनाथनामधेयस्य शतभुजानक्षत्रे कुम्भराशोजातस्य नरेन्द्रनामधेयस्य अनुराधानक्षत्रे वृश्चिकराशोजातस्य चिरदीप्नामधेयस्य अनुराधानक्षत्रे वृश्चिकराशोजातस्य मन्वितानाम्न्याः मघानक्षत्रे सिंहराशोजातायाः गुरुदेवप्पनामधेयस्य उत्तराभाद्रनक्षत्रे मीनराशोजातस्य मल्लिकार्जुननामधेयस्य मूलानक्षत्रे धनुराशोजातस्य हेमन्तकुमार यस्यन्नामधेयस्य पुष्यानक्षत्रे कर्काटकराशोजातस्य आदर्श KR नामधेयस्य मघानक्षत्रे सिंहराशोजातस्य चन्नवीरम्मानाम्न्याः रेवतीनक्षत्रे मीनराशोजातायाः निरूपनामधेयस्य अनुराधानक्षत्रे वृश्चिकराशोजातस्य सन्तोषनामधेयस्य शतविधानक्षत्रे कुम्भराशोजातस्य नन्दीशनामधेयस्य वृश्चिकराशोजातस्य केशवनामधेयस्य मिथुनराशो आर्द्रानक्षत्रे जातस्य अज्जप्पनामधेयस्य कृत्तिकानक्षत्रे मेषराशोजातस्य सचिन्नामधेयस्य श्रवणानक्षत्रे मकरराशोजातस्य मणियस्यन्नामधेयस्य मघानक्षत्रे सिंहराशोजातस्य अंजनकुमारनामधेयस्य पुनर्वसुनक्षत्रे मिथुनराशोजातस्य सन्तोषसज्जन्नामधेयस्य रोहिणीनक्षत्रे वृषभराशोजातस्य मञ्जुनाथशर्मणः उत्तराभाद्रानक्षत्रे मीनराशोजातस्य गायत्रीनाम्न्याः उत्तरानक्षत्रे कन्याराशोजातायाः ललितानाम्न्याः श्रवणानक्षत्रे मकरराशोजातस्य रतनानाम्न्याः वृणीनक्षत्रे मेषराशोजातस्य रमेशनामधेयस्य उत्तराभाद्रानक्षत्रे मीनराशोजातस्य इन्दिरानाम्न्याः अश्विनीनक्षत्रे मेषराशोजातस्य नागराजनामधेयस्य अनुराधानक्षत्रे वृश्चिकराशोजातस्य युवराजनामधेयस्य कृत्तिकानक्षत्रे वृषभराशोजातस्य शशिकुमारनामधेयस्य श्रवणानक्षत्रे मकरराशोजातस्य हरीशनामधेयस्य पुनर्वसुनक्षत्रे मिथुनराशोजातस्य नागराजनामधेयस्य अनुराधानक्षत्रे वृश्चिकराशोजातस्य नरेशबाबुनामधेयस्य उत्तराषाढानक्षत्रे धनुराशोजातस्य अनिलकुमारनामधेयस्य पुनर्वसुनक्षत्रे मिथुनराशोजातस्य गंगाधरनामधेयस्य धनिष्ठानक्षत्रे मकरराशोजातस्य नन्दीशकुमारनामधेयस्य अनुराधानक्षत्रे वृश्चिकराशोजातस्य कौशिकनामधेयस्य मृगशिरानक्षत्रे मिथुनराशोजातस्य सम्पत्कुमारनामधेयस्य मृगशिरानक्षत्रे मिथुनराशोजातस्य अंजनकुमारनामधेयस्य पुनर्वसुनक्षत्रे मिथुनराशोजातस्य श्रवणबसवनामधेयस्य शुभनक्षत्रे शुभराशोजातस्य
लोहित प्रीनावधेयस्य भरणीनक्षत्रे मेषराशिराजस्य अनिलकुमारनावधेयस्य उत्तराभाद्रानक्षत्रे बसय्यनावधेयस्य शरणबसय्यनावधेयस्य मिथुनराशिराजस्य महादेवनावधेयस्य मघानक्षत्रे सिंहराशिराजस्य विजय बियन्नावधेयस्य कोणीनक्षत्रे वृषभराशिराजस्य जीविकानाम्न्याः उत्तराषाढनक्षत्रे मकरराशिराजस्य दीपिकानाम्न्याः पुष्यनक्षत्रे कर्काटकराशिराजस्य बालशे गुरु नामधेयस्य रोहिणीनक्षत्रे वृषभराशिराजस्य तिलकुमारनामधेयस्य वृश्चिकराशो राशस्य तुलार विशाखानक्षत्रे तुलाराशिराजस्य प्रवीणनामधेयस्य शुभनक्षत्रे शुभराशिराजस्य जगदीपनामधेयस्य उत्तराषाढनक्षत्रे मकरराशिराजस्य हर्षितनामधेयस्य मिथुनराशिराजस्य भगवान् गंगाधरयस्नामधेयस्य मूलानक्षत्रे धनुराशिराजस्य राजीवीशेट्टीनाम्न्याः स्वातिनक्षत्रे तुलाराशिराजस्य निशा विनोदशेट्टीनामधेयस्य रेवतीनक्षत्रे मीनराशिराजस्य शान्विक् विनोदशेट्टीनामधेयस्य श्रवणानक्षत्रे मकरराशिराजस्य विनोदशेट्टीनाम्न्याः रोहिणीनक्षत्रे वृषभराशिराजस्य धनराजनामधेयस्य पूर्वाषाढनक्षत्रे धनुराशिराजस्य यतीशनामधेयस्य मूलानक्षत्रे धनुराशिराजस्य मुनिपापय्यनामधेयस्य मघानक्षत्रे सिंहराशिराजस्य मंजुनाथ सदाशिव ज्ञाननामधेयस्य स्थानक्षत्रे कन्याराशिराजस्य शुचिनामधेयस्य धनिष्ठानक्षत्रे कुम्भराशिराजस्य मयूरीसिन्धेनाम्न्याः उत्तरानक्षत्रे सिंहराशिराजस्य लोहितानाम्न्याः भरणीनक्षत्रे मेषराशिराजस्य परिमळाभायिनामधेयनाम्न्याः चित्तानक्षत्रे तुलाराशिराजस्य ओम वत्सलानाम्न्याः रोहिणीनक्षत्रे वृषभराशिराजाः हेमलतानाम्न्याः पुष्यानक्षत्रे कर्काटकराशिराजस्य नारायणनामधेयस्य वृषभराशौ मृगशिरानक्षत्रे जातस्य गिरीशनामधेयस्य धनिष्ठानक्षत्रे कुम्भराशिराजस्य सुधानाम्न्याः मूलानक्षत्रे धनुराशिराजस्य सोमशेखर बसवराज जरसंगीनाम्न्याः नामधेयस्य कुम्भराशिराजस्य कार्तिकनामधेयस्य आर्द्रानक्षत्रे मिथुनराशिराजस्य रमेशमहादेव दवडतेनाम्न्याः नामधेयस्य उत्तराफल्गुनीनक्षत्रे सिंहराशिराजस्य रेश्मानाम्न्याः स्वातिनक्षत्रे तुलाराशिराजस्य नागराजपीनामधेयस्य अनुराधानक्षत्रे वृश्चिकराशिराजस्य प्रकाशनामधेयस्य अनुराधानक्षत्रे वृश्चिकराशिराजस्य विजयकुमारनामधेयस्य मृगशिरानक्षत्रे वृषभराशिराजस्य प्रेमकुमार आचार्यनामधेयस्य चित्तानक्षत्रे कन्याराशिराजस्य मेघना यन्यस्नामधेयस्य सिंहराशिराजस्य मघानक्षत्रे ओम गीताबलीनामधेयस्य मीनराशिराजस्य रेवतीनक्षत्रे बसवराजनामधेयस्य आश्लेषानक्षत्रे कर्काटकराशिराजस्य शमन्तनामधेयस्य हस्तानक्षत्रे कन्याराशिराजस्य विश्वनाथनामधेयस्य पुष्यानक्षत्रे कर्काटकराशिराजस्य रुक्मिणीनाम्न्याः स्वातिनक्षत्रे तुलाराशिराजस्य वासुदेवकेयस्नामधेयस्य रोहिणीनक्षत्रे वृषभराशिराजस्य पालाक्षी विश्वनाथनामधेयस्य अनुराधानक्षत्रे वृश्चिकराशिराजस्य शीला हिरेहोळीनामधेयस्य ज्येष्ठानक्षत्रे वृश्चिकराशिराजस्य शोभानाम्न्याः पूर्वाषाढानक्षत्रे धनुराशिराजस्य हेमनाथप्रियानामधेयस्य अनन्तप्रियानामधेयस्य आश्लेषानक्षत्रे कर्काटकराशिराजस्य हरिप्रियानाम्न्याः पुष्यानक्षत्रे कर्काटकराशिराजस्य हंसानाम्न्याः आश्लेषानक्षत्रे कर्काटकराशिराजस्य कुन्धानाम्न्याः पुरुषोर्क्षत्रे मिथुनराशिराजस्य नेत्रावती जयनामधेयस्य धनिष्ठानक्षत्रे कुम्भराशिराजस्य रत्नाकर आचार्यनामधेयस्य
चित्तानक्षत्रे कन्या राशिराजस्य संस्कृति आचार्यनामधेयस्य धनिष्ठानक्षत्रे कुम्भराशिराजस्य रत्नाकर आचार्यनामधेयस्य कृत्तिकानक्षत्रे मेषराशिराजस्य प्रणव आचार्यनामधेयस्य मूलानक्षत्रे धनुराशिराजस्य सिंचर आचार्यनामधेयस्य पूर्वा भाद्रानक्षत्रे कुम्भराशिराजस्य काव्यनामधेयस्य आर्द्रानक्षत्रे शिवगामीनां याः हस्तानक्षत्रे कन्याराशिराजस्य छायानां याः रेवतीनक्षत्रे मीनराशिराजस्य नीलाक्षशर्मनामधेयस्य अनुराधानक्षत्रे वृश्चिकराशिराजस्य विनुता बीवीनां याः रोहिणीनक्षत्रे वृषभराशिजाता याः आरतीनां याः कन्याराशिजाता याः विनयनामधेयस्य विशाखानक्षत्रे वृश्चिकराशिजातस्य पवनकुमारनामधेयस्य चित्तानक्षत्रे तुलाराशिजातस्य महान्तेशप्प नागप्प हुरळिकुप्पीनामधेयस्य मघानक्षत्रे सिंहराशिजातस्य विनायकनामधेयस्य रोहिणीनक्षत्रे वृषभराशिजातस्य रत्नाकरयं नामधेयस्य चित्तानक्षत्रे कन्याराशिजातस्य श्रीनारायणनामधेयस्य अनुराधानक्षत्रे वृश्चिकराशिजातस्य वसन्तीनां याः मूलानक्षत्रे धनुराशिराजस्य नेत्राशेखरनामधेयस्य अनुराधानक्षत्रे वृश्चिकराशिजातस्य समर्थ विट्टगिरीनामधेयस्य चित्तानक्षत्रे कन्याराशिजातस्य नागराजनामधेयस्य अनुराधानक्षत्रे वृश्चिकराशिजातस्य ईरण्यबाळूरगिनामधेयस्य चित्तानक्षत्रे कन्याराशिजातस्य जयश्री विजयनामधेयस्य पूर्वा फल्गुनीनक्षत्रे सिंहराशिजातस्य सौम्यानां याः उत्तराषाढानक्षत्रे मकरराशिजातस्य अभिषेकनामधेयस्य रोहिणीनक्षत्रे वृषभराशिजातस्य रेणुकानां याः आर्द्रानक्षत्रे मिथुनराशिजातस्य उमेशनामधेयस्य वृषभराशिजातस्य परं नामधेयस्य उत्तराफल्गुनीनक्षत्रे कन्याराशिजातस्य ईश्वरनामधेयस्य कृत्तिकानक्षत्रे वृषभराशिजातस्य राजेशनामधेयस्य चित्तानक्षत्रे तुलाराशिजातस्य वीणानां याः रोहिणीनक्षत्रे वृषभराशिजातस्य श्यामप्रसादनामधेयस्य मकरराशिजातस्य विजयश्यामप्रसादनामधेयस्य मीनराशिजातस्य अमोदप्रसादशक्तिनामधेयस्य कुम्भराशिजातस्य आकर्ष्यामप्रसादनामधेयस्य मिथुनराशिजातस्य तेजस्विनी सुमती देवी नामयाः तुलाराशिजातस्य कार्तिकनामधेयस्य उत्तराषाढानक्षत्रे मकरराशिजातस्य पूर्विका नाम्याः उत्तरानक्षत्रे कन्याराशिजातायाः देवराजनामधेयस्य पूर्वाभाद्रानक्षत्रे मीनराशिजातस्य जयबसवानन्दस्वामीजीनामधेयस्य उत्तराषाढानक्षत्रे मकरराशिजातस्य सन्ध्याराणीनाम्याः कुब्बानक्षत्रे सिंहराशिजातायाः सुजातानां याः स्वातीनक्षत्रे तुलाराशिजातस्य शैलानां याः पुष्यानक्षत्रे कर्काटकराशिजातस्य अनिता घोरपणिनामधेयस्य विशाखानक्षत्रे तुलाराशिजातस्य आशानाम्याः आश्लेषानक्षत्रे कर्काटकराशिजातस्य नारायणनामधेयस्य विशाखानक्षत्रे वृश्चिकराशिजातस्य पुष्पलतानां याः हस्तानक्षत्रे कन्याराशिजातस्य वेङ्कटेशनामधेयस्य वृषभराशिजातस्य शिवजोगप्प बसवराज मज्जगी नामधेयस्य कुम्भराशिजातस्य कविनागनामधेयस्य वृश्चिकराशिजातस्य मन्विता बी नामधेयस्य शुभनक्षत्रे शुभराशिजातस्य वेङ्कटजयलक्ष्मीनां याः हस्तानक्षत्रे कन्याराशिजातस्य शङ्करषण्डिगेनामधेयस्य अनुराधानक्षत्रे वृश्चिकराशिजातस्य अशोकरामगौडनामधेयस्य
नामधेयस्य उत्तरानक्षत्रे कन्याराशौ जातस्य मनीषनामधेयस्य आश्लेषानक्षत्रे कर्काटकराशौ जातस्य श्रेयस्नामधेयस्य शुभनक्षत्रे शुभनाशौ जातस्य हस्तानक्षत्रे कन्याराशौ जातस्य मान्देशनामधेयस्य सिंहराशौ जातस्य महेशनामधेयस्य मघानक्षत्रे सिंहराशौ जातस्य अनुषा वेङ्कटेशनामधेयस्य कृत्तिकानक्षत्रे मेषराशौ जातस्य सुमन् नामधेयस्य सुमन् पियन् नामधेयस्य पूर्वाभाद्रनक्षत्रे कुम्भराशौ जातस्य एम्पी लोकेशनामधेयस्य धरणीनक्षत्रे मेषराशौ जातस्य सचिन् नाम्न्याः मूलानक्षत्रे धनुराशौ जातस्य वन्दना शिवकुमार नामधेयस्य रोहिणीनक्षत्रे वृषभराशौ जातस्य शिवराज नामधेयस्य कुम्भराशौ जातस्य लक्ष्मीनाम्न्याः मेषराशौ जातस्य अभिषेक नामधेयस्य चित्तानक्षत्रे कन्याराशौ जातस्य यतीशकुमार एम नामधेयस्य ज्येष्ठानक्षत्रे वृश्चिकराशौ जातस्य शिवरुद्रय्य हिरेमठनामधेयस्य स्वातिनक्षत्रे तुलाराशौ जातस्य अनुसूया बडिगेर नामधेयस्य श्रीनक्षत्रे वेदनाशौ जातस्य पालाक्षनामधेयस्य उत्तरानक्षत्रे कन्याराशौ जातस्य रुक्मिणीनाम्न्याः स्वातिनक्षत्रे तुलाराशौ जातस्य धनुष्यानाम्न्याः उत्तराभाद्रानक्षत्रे उत्तराभाद्रपदानक्षत्रे मीनराशौ जातस्य प्रमोदनामधेयस्य चित्तानक्षत्रे कन्याराशौ जातस्य निङ्गप्प अपटीनामधेयस्य चित्तानक्षत्रे वृश्चिकराशौ जातस्य चित्तानक्षत्रे तुलाराशौ जातस्य सर्वेषां सह कुटुम्बशिष्टकाम्यार्थफलसिद्ध्यर्थम् सर्वेषाम् आस्तिकभक्तमहाजनानां सपुत्रः पुत्रिकयोः सभ्रातृकयोः साश्रितबन्धुजनवर्गयोश्च जन्माभ्यासादेव जन्मप्रभृति एतत्क्षणपर्यन्तं बाल्ये वयसि कौमारे वने वार्धकेषु च जाग्रत्स्वप्नसुप्त्यवस्थासु मनोवाक्कायकर्मेन्द्रियज्ञानेन्द्रियव्यापारैः कामक्रोधलोभमोहपदमात्सर्यादिभिः सम्भावितानाम् अस्मिन् जन्मनि पूर्वजन्मनि जन्मजन्मान्तरेषु च ब्रह्महत्यासुरापानस्वर्णस्तेज गुरुतर्पगमन उद्भूतानां समरूपपातकानां क्षिप्तायाः शरणागतायाः प्रभ्राजितायाः संसर्गनिमित्तानाम् असत्प्रतिग्रह वृक्षच्छेदधान्यनौप्यपरुस्तेज शूद्रप्रेष्यत्व अंजहीनसख्य सुतत्यागदारविक्रय मातृद्रोह पितृद्रोह गुरुद्रोह स्वामिद्रोह कृतघ्नत्वनिष्ठभाषण क्षेत्रहरणादि आदतायुक्तदोषपरिहारार्थम् दत्तापहरण प्रेष्यत्वविघातन परपञ्चन परनिन्दन परधन परदारापहरण पांसादि निषिद्धभक्षण निमित्तानां गार्हस्थ्य पंचमहायज्ञादि अकर्ण निमित्तानां महापातकानाम् अतिपातकानाम् उपपातकानां समपातकानां संकलीकरणानां मलिनीकरणानाम् अपात्रीकरणानां जातिभ्रंशकरणानां प्रकीर्णकानां जाग्रतः सकत्कृतानाम् अज्ञानपश्चाभ्यस्तानां निरन्तराभ्यस्तानां चिरकालाभ्यस्तानाम् एवं नवानां नवविधानां बहूनां बहुविधानां सर्वेषां पापानां परोदरार्थं महादेवादीनां प्रसादसिद्ध्यर्थम् आदित्यात्मकश्रीरुद्रप्रसादसिद्ध्यर्थं शरीरे वर्तमानवर्तिष्यमाणसमस्तरोगपीडपरिहारद्वारा क्षिप्र आरोग्यसिद्ध्यर्थम् इष्टदेवता कुलदेवता प्रसादसिद्ध्यर्थं प्रसादेन करिष्यमाणकर्मणः अतिशिलफलसिद्ध्यर्थं परैः कृतक्रियमाणकरिष्यमाण सकलमन्त्रतन्त्रयन्त्रौषध विषचूर्णप्रयोगकृत्या जनितसकल उपद्रवशान्त्यर्थम् आध्यात्मिक आदिदैविक आदिभूतिक नवदमजनिततावत्तजनित्यर्थं गृहे वसतां द्विपदां चतुष्पदां च नीरोग्यशतायुष्यसिद्ध्यर्थं पुत्रपौत्रधनधान्यतेजोलक्ष्म्यादि सकलसम्पत्समृद्ध्यर्थं श्रीबसवेश्वरक्षेत्रे सान्निध्याभिवृद्धिपूरक नित्योत्सवपक्षोत्सवमासोत्सव अयनोत्सव संवत्सरोत्सवादीनां दिने दिने अभिवृद्ध्यर्थं क्षेत्रे कृत ईर्डोद्धारकार्यः निर्विघ्नेन प्रथमाप्त्यर्थं श्रीबसवेश्वरस्य पूर्ण अनुग्रहप्रसारसिद्ध्यर्थम् श्री परमेश्वर प्रीत्यर्थम अतिरुद्र महायाग महाप्रायश्चित्त मंगल शिवाराधनं कर्म करिष्ये। ओम भद्रं गृह्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्जगत्राः स्त्रीरङ्गैः स्पृष्टवागुंसस्तनूभिः यशेमदेवहितं जदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओम शान्तिः शान्तिः शान्तिः। नमो प्रातपरजय नमो गणपतजय नमः प्रमथपतजय नमस्तेस्तु लंबोदराजैकरन्ताय विघ्नाशिने शिवसुताय श्रीवरदमूर्तये नमः। ओम नमो हिरण्यपार्वेशेतान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां
पतजे नमो नमः सस्मिन्दराज तुषीमते पृथ्वीजाम्बरते नमो नमो पुरुषाय व्याधिनेन्द्रादाम्बरते नमो नमो हरिकेशायोपवीतरे पुष्टादाम्बरते नमो नमो भवस्य हेत्यै जगताम्बरते नमो नमो रुद्राजात्माने क्षेत्राणां पतजे नमो नमः सूताजाहञ्चाजपदाम्बरते नमो नमो रोहिताय स्थपतजे क्षाणाम्बरते नमो नमो मन्त्रिणे पाण्डाय पक्षाणाम्बरते नमो नमो भुवन्तजे वारिवस्कृतायोषधीनाम्बरते नमो नमः उच्चैर्भोगायाम्बरते प्रतीदां पतजे नमो नमः कृत्स्नवीताय यथापते सुप्तनाम्बरते नमः नमः सहमानाय व्याधिन आव्याधिनीनाम्बरते नमो नमः कुमाय निषङ्गिणे स्तेनानाम्बरते नमो नमो निषङ्गिण ईशुनाम्बरते नमो नमो वञ्चते परिवञ्चते स्तायूनाम्बरते नमो नमो चेरवे प्रतिराजान्यानाम्बरते नमो नमः सकाविभ्यो लिखागुन्दुभ्यो मुष्णाताम्बरते नमो नमो शिवभ्यो नक्तन्दरध्वप्रगन्तानाम्बरते नमो नमः उष्णीषणे गिरिचराय कुरुञ्चानाम्बरते नमो नमः ऋषभभ्यो तन्वायुभ्यश्च ओ नमो नमः आतन्तानेभ्यः प्रतिदधानेभ्यश्च ओ नमो नमः आदच्छद्भ्यो विसृजद्भ्यश्च ओ नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च ओ नमो नमः आसीनेभ्यश्च दानेभ्यश्च ओ नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च ओ नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च ओ नमो नमः सुभाभ्यश्चावृद्भ्यश्च ओ नमो अश्वेभ्योऽष्टपदिभ्यश्च ओ नमः नम आव्याधिनीभ्यो विद्यन्तीभ्यश्च वो नमो नमो उगणाभ्यस्त्रिभ्यश्च वो नमो नमोक्षेभ्यो वृत्सपदिभ्यश्च वो नमो व्रातेभ्यो व्रातपदिभ्यश्च वो नमो गणेभ्यो गणपतिभ्यश्च वो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो भाद्भ्यः क्षुल्लकेभ्यश्च वो नमो रथिभ्यो रथेभ्यश्च वो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमस्तेनाभ्यश्चेनाभ्यश्च वो नमो नमः क्षत्रिभ्यः सङ्ग्रहेतुभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कुञ्जिष्टेभ्यो विषादेभ्यश्च वो नमो नमः इषुभ्यो धन्वकृद्भ्यश्च वो नमो मृगजुभ्यश्वनिभ्यश्च वो नमो नमः पतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युत्पगेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिविविष्टाय च नमो बीजुष्टमाय च शुभदे च नमो अप्रस्वाय च द्वापदाय च नमो तथते च वर्षीयते च नमो वृद्धाय च संवृद्धने च नमो अग्रिजाय च प्रथमाय च नमः आगमेजादिनाय च नमः श्रीभ्यजाय च श्रीभ्याय च नमः ऊर्जाय च सुन्द्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च पदराय च नमो मध्यमाय च प्रगद्भाय च नमो जघन्याय च बुद्धिजाय च नमः स्वोभ्याय च प्रतिश्रय्याय च नमो याम्याय च दक्षिण्याय च नमः उर्वर्याय च अखिल्याय च नमः श्लोक्याय च साम्याय च नमो वन्द्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आशुषाय च नमः शूराय च रवीन्द्रते च नमो पर्विणे च परोधिने च नमो बिल्बिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुर्लभ्याय च हन्याय च नमो धृष्णवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गणे च नमने च नमस्तीक्ष्णे च वेतायुधे च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च दीप्याय च नमः सूद्याय च सरस्याय च नमो नाट्याय च वैशन्ताय च नमः कूप्याय च दात्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रजाय च दात्याय च नमो वात्याय च रेष्मिजाय च नमो भास्कर्याय च नमः स्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमो उग्राय च धीराय च नमो ग्रैवधाय च दूरेवधाय च नमो इन्द्रे च हरीसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च लोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थाय च पूज्याय च नमः प्राज्याय च राज्याय च नमः सुतरणाय च उत्तरणाय च नमः आतार्याय च आद्याय च नमः शुष्याय च सैन्याय च नमः सुकृत्याय च प्रवाख्याय च नमः हिरण्याय च प्रवथ्याय च नमः किंशिलाय दक्षिणाय च नमः कपर्दिने च पुरस्तिने च नमो गोष्ठाय च गृह्याय च नमः प्रज्याय च ज्येष्ठ्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ठ्याय च नमः पाकं सुद्याय च रजस्याय च नमः शिष्याय च हृत्याय च नमो लोक्याय च ओर्त्याय च नमः ऊर्जाय च सूर्म्याय च नमः पर्ण्याय च वर्णसद्याय च नमो प्रमाणाय च विघ्नते च नमः आक्षिरते च प्रक्षिरते च नमो कृतिकेभ्यो दिवामृतेभ्यो नमो क्षीणकेभ्यो नमो जन्मत्केभ्यो नमः आनघतेभ्यो नमः आमीवत्केभ्यः ॐ शान्तिः शान्तिः शान्तिः
ॐ सहस्राणि सहस्रधा बाहुवोस्तव हेतजः तासामीशानो भगवः पराजीरामुखाकृति ॐ भूर्भुवस्वरों साम्बसदाशिवरुद्रान्म आवाहयामि आवाहित साम्बसदाशिवरुद्राज नमः ध्यानं समर्पयामि आवाहनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि स्नानं करिष्ये ॐ नमो भगवते रुद्राय हरिः ॐ नमस्ते रुद्रमञ्जव उतो तैषजे नमः नमस्ते अस्तन्मने भाभ्यां तते नमः यात इषुः शिवतमाजिवं बभूवते धनुः शिवासरव्या यातपतजानो रुद्रमणया याते रुद्रशिवा तनूरघोरापापकाशिनी तजानस्तनुवासन्तपजागिरिहन्ताभिजाकशीः यामिहङ्गिरिहन्तहस्ते वृषस्तवे शिवाङ्गिरित्रतां कुर्माहिकं श्रीः पुरुषं जगत् शिवे नवतसा त्वागिरिशाच्छावदामदयि यथा नः सर्वविद्यकरलक्ष्मकं सुमनादत् अध्यवोदधिवक्ता प्रथमो दैव्योऽभिषक् अहेयश्च सर्वान्दं भजन् सर्वाश्चजाधान्यः असौ यस्ताम्रो अरुण उत बभ्रस्वमङ्गलः एते मां रुद्रा विदो दिक्षुश्रिताः सहस्रशो वैशागुंषेण ईमहे असौ योपसर्पति नीलग्रीवो विलोकितः उदैनं गोपा अदर्शन्नदर्शन्नदहार्यः उदैनं विश्वाभूतारसदष्टो वयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय नीरुषे अथो ये अस्त्रत्वानोहं तेभ्यो गणं नमः प्रमुञ्च सन्वतस्त्वभुजोदात्मजोद्यां याश्च हस्तैरपराता भगवोप आवतत्यथदुस्वगं सहस्राक्षसदे शुभे निशीर्यशल्यानां मुखाशिवो न स्मराभव विद्यं धनुःकवर्तिनोषद्योबाणमागं उत अनेकं नस्येव आभुरस्त्रिशङ्कते याते हेतन्मेतमहस्ते भूवते धनुः प्रजास्मान विश्वतस्तमचक्षुरापरिभुजा नमस्ते अस्वादिभाजानां कृष्णवे उवाभ्यां ते नमो वाभ्यान्तवदन्दने परिते धन्नरो हेतरस्नां मृणक्तो विश्वः अथो य इषुरिस्तपारे अस्मन्निषेहितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय प्रियं वदाय त्रिपुरान्तकाय त्रिकाग्निकाराय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः नमो हरिञ्जमाहवेदे दान्ये दिशां च प्रदे नमो नमः वृक्षेभ्यो ऋकेतेभ्यो पशूनां प्रदे नमो नमः सुन्दराय ऋषीमते पक्षीणां प्रदे नमो नमः भद्रशाय विद्याधिनेन्द्राणां प्रदे नमो नमः हरिकेशायोपवेदिने पुष्टानां प्रदे नमो नमः भवस्य हेत्ये जगतां प्रदे नमो नमः रुद्राजात्माविने क्षेत्राणां प्रदे नमो नमः स्तोताजाहञ्जायनानां पतजे नमो नमो रोहिताय स्थपतजे रक्षाणां प्रदे नमो नमो मृणे पाणिताय कक्षाणां प्रदे नमो नमः भुवन्तजे वारिवस्तिदायुषधीनां प्रदे नमो नमः उच्चैर्घोषाय क्रन्दते वृत्तीनां प्रदे नमो नमः स्नवीताय धावते सत्त्वनां पतजे नमः नमः सहमानाय व्याधिनः व्याधिनीनां प्रदे नमो नमः ककुमाय निषङ्गिणे सेनानां प्रदे नमो नमः निषङ्गिण इषुरिमते दुष्कराणां प्रदे नमो नमः वञ्चते परिवञ्चते स्तायूनां प्रदे नमो नमो निचेरवे परिचरायारण्यानां प्रदे नमो नमः श्रीकाविभ्यो दिशागन्धुभ्यो विष्टदां प्रदे नमो नमो सुमभ्यो नक्षत्रभ्यप्रगन्तानां प्रदे नमो नमः उष्णीषिणे गिरिचराजकुञ्जानां प्रदे नमो नमः इषुमभ्यो जन्माभिभ्यश्च वो नमो नमः आसन्धानेभ्यः प्रतिधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्युद्भ्यश्च वो नमो नमः आसीनेभ्यश्च दानेभ्यश्च वो नमो नमः सुपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सुभाभ्यस्वामनिभ्यश्च वो नमो नमो अश्वेभ्योऽष्टपदिभ्यश्च वो नमः नमः व्याधिनीभ्यो विद्युन्देभ्यश्च वो नमो नमो गणाभ्यश्च कुम्भरेभ्यश्च वो नमो नमो वृक्षेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो रूपेभ्यो स्वरूपेभ्यश्च वो नमो नमो महद्भ्यः खुल्लकेभ्यश्च वो नमो नमो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः क्षत्रेभ्यः सङ्ग्रहेभ्यश्च वो नमो नमः सक्षद्भ्यो रथकारेभ्यश्च वो नमो नमः कुलानेभ्यः कर्मानेभ्यश्च वो नमो नमः कुञ्जिष्टेभ्यो निशानेभ्यश्च वो नमो नमः योभ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यश्वनिभ्यश्च वो नमो नमः शब्दश्चपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युत्तकेनाय च नमः सहस्राक्षाय च
शतधन्वने नमो गिरिशाय त्रिविष्टाय नमो ईशस्वाय नमो अक्षस्वाय वामनाय नमो गहते वर्णीयते नमो वृद्धाय संवृद्धने नमो गिरिजाय प्रथमाय नमः आशवेताय नमः शीघ्रयाय शीघ्राय नमः ऊर्जाय पुण्याय सोर्जाय दीप्याय नमो ज्येष्ठाय कनिष्ठाय नमः पूर्वजाय प्रधाय नमो मध्यमाय भगवाय नमो कन्याय बुद्धिजाय नमस्तोभ्याय प्रतिभयाय नमो याम्याय दक्षेम्याय नमः पूर्वर्याय दक्षिण्याय नमस्तोभ्याय सान्याय नमो ज्ञाय कक्षाय नमः श्रवाय प्रतिश्रवाय नमः आश्रयणाय सुखाय नमः शूराय नमः नमो वर्मिणे वरोधिने नमो विमिने कवचने नमः श्रुताय श्रुतसेनाय नमो नन्दभ्याय नमो विष्णवे प्रवृषाय नमो दूताय प्रहिताय नमो निषिङ्गणे नमस्ते कृष्णे वेदाय नमः स्वायुधाय सुधन्वने नमः स्वत्याय तवत्याय नमः कात्याय नमः नमस्तूद्याय सरस्याय नमो आद्याय च वै सन्ताय नमः कूप्याय नाट्याय नमो वृषाय वृष्याय नमो मेघ्याय विद्युत्याय नमः एभ्यजाय नमो वात्याय रेश्मिजाय नमो बाष्पव्याय वास्तुवाय नमः सोमाय रुद्राय नमः ताम्राय रुणाय नमः शृङ्गाय पशुपतये नमः उग्राय भीमाय नमो ग्रेवधाय दूरे वधाय नमो प्रेतहनीसे नमो वृक्षेभ्यो हरिकेशेभ्यो नमः साराय नमः शम्भवे नमजोभवे नमः शङ्कराय मयस्कराय नमः शिवाय शिवतराय नमः तीर्थ्याय पुण्याय नमः पार्याय पार्याय नमः तरणाय उत्तरणाय नमः आचार्याय राज्याय नमः शुक्याय भेन्याय नमः सिगत्याय प्रवाक्याय नमः एरण्याय प्रपथ्याय नमः किंशिलाय दक्षिणाय नमः कवर्धने पुरस्तजय नमो गोष्ठ्याय गृह्याय नमस्तत्याय गेष्ट्याय नमः कात्याय यक्वरेष्ठाय नमो कृतय्याय निवेष्ठ्याय नमः पाकं गुह्याय तदस्याय नमः शुष्क्याय हरत्याय नमो दोप्याय दोलप्याय नमः ऊर्जाय सौम्याय नमः प्रण्याय पर्णगद्याय नमो ब्रह्माणाय विघ्नते नमः आक्षिरते प्रक्षिरते नमो वक्किरिकेभ्यो देवागुदेभ्यो नमो क्षीणकेभ्यो नमो जन्मकेभ्यो नमः आनकृतेभ्यो नमः आमीवक्केभ्यः द्रापे अन्धसस्पदे दरिद्रन्दीरलोहिता येषां पुरुषाणाम् येषां पशूनां बाभेर्मारोमो येषां चिन्तनावद याते रुद्रशिवा नमो शिवा विश्वा हवेषति शिवा रुद्रस्य भेषति तदा नो हृदिवसे इमागं रुद्राय तपसे कवचने क्षरद्वीराय प्रभरामहे मतिं यथा नश्यमसद्विपदे ऋतुस्वदे विष्णुं पुष्टङ्ग्रामे अस्मिन्ननातरं मृडानो रुद्रो भरोमेऽस्य क्षरद्वीराय नमसा विधेमते यच्छन्दजोष्टमुराजदेवता तदश्चावतमद्रप्रणीतौ मानो महान्तपुतमानो अर्भकं मानवक्षन्तपुतमानोक्षितं मानो विधेयं मोदपात्रं प्रजामानस्तनवोर्ध्वरीरिषः मानस्तोकेतनजयमान आयुषिमानो गोषमानुष्वेश्वरीरिषः वीरान्मानो रुद्रभागोधेर्विष्पन्तोर्मसाविधेवते आरात्ते गोघ्नपतपूर्वषघ्ने क्षरद्वीराय सुन्दवस्मेते अस्तु रक्षा च नो अधिजदेव प्रोह्यथा च नश्चर्मयच्छद्विरहाः सुहिष्टुतं गर्भसंयुवानं मृगन्नधीममुपहस्तमुग्रं मृडादिरुद्रे रुद्रस्वानो अन्यन्ते अस्मनिवपन्तुसेनाः हरिणो रुद्रस्य हेतृप्रणक्वैत्रे रुद्रन्मतिरखायोः अवस्थिरा भगवद्भस्तनुष्वमेद्रश्लोकाय तनजाय वरजा मीढुष्टमशिवतमशिवो न समनाभव परमे वृक्षादिवन्विधाय कृत्रिमधान आचरविनाकं बिभ्रदाकषि विकिरीटविलोहितनमस्ते अस्तु भगवः यास्ते सहस्रगं हेतजोऽन्यमस्मन्निवन्दुनाः सहस्राणि सहस्रता बाहुवोस्तव हेतजः तासामीशानो भगवत्प्रातीरामुखाग्रहे सहस्राणि सहस्ररोजेर्द्राणि भूम्यां येषाकं सहस्रजोतने धन्वात्मभि अस्मिन्मात्तरन्तरिक्षे भवाभि नीलग्रीवाश्रुतिगन्धाः नीलग्रीवाश्रुतिगन्धाः ये वृक्षेषु सत्पुञ्जनीलग्रीवालोहिताः ये भूतानामधिपतजोशिखासः कवर्दिनः ये अन्येषु विद्यन्ति पात्रैर्विरोधनानि ये पथाम्बतिरक्ष ऐलपदाजुलः ये तीर्थानि प्रतरन्तरिषावन्तोरषङ्गिणः य एतां दशभूजागं सप्तदिशो रुद्रादुष्टे तेषागं सहस्रयोजने प्रसन्वात्मभि नमो रुद्रेभ्यो ये पृथिव्याञ्जयेऽन्तरिक्षे ये दिव्येषां नम्बातो परिषदवस्तेभ्यो दश प्राति दश दक्षिणा दश प्रदीर्घो देर्घोर्द्वास्तेभ्यो नमस्ते भजन्तेदं विष्णोजस्तरो द्वेष्टितं वोजम्भे दधामि हर नमः पार्वती पदये हर हर महादेव मम मृत्युन्नश्यत्वादिर्वर्धताम् ॐ शान्तिः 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 ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकवबन्धान् मृत्योर्मुक्षीयतामृतात्
यो रुद्रो अग्नम यो ओषधेभ्यो रुद्रो विश्वासुरामवेशस्मै रुद्रार्भवस्तु तमष्टोषिजस्पृशस्पृशन्ताजो विष्णुस्तक्षजदेवेशस्य यक्ष्वाहेतो ऊर्वरसाजगृन्नवो देवगृन्नवस्य अयं मे हस्तो भगवान् अयं मे भगवत्रः अयं मे विष्णुभे षडोदिकं शिवापरमर्शनः ये ते सहस्रवै सम्भाषामृत्योमृत्याधन्तवे तान् यज्ञस्य वाजरासुरपानवजामहे मृत्युवे स्वाहा मृत्युवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युञ्जये पाहि सदाशिवो ॐ शान्तिः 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 ॐ युवं वस्त्राणि विविधार्थाते युवोर्चितां तवोदुर्गाः अवादिरतमृतानि विश्वारतेन मित्रावणाशदेथे वस्त्रयुग्मं समर्पयामि ॐ गन्धद्वाराम्बरादृशां नित्यपुष्टाङ्गीषणीम् ईश्वरीं सर्वभूतानां तामिहोपज्येष्यं गन्धां धारयामि अर्चितप्रार्चितप्रियमेधासोऽर्चिता अर्चन्तपुत्रिका उदपरन्नधिष्णुच्युता अक्षरां समर्पयामि आयभेदप्रायोर्वारोहं दुष्पुणीः सदाष्टकुण्डलीकाणरुद्रस्य घायवे पुष्पाणि च समर्पयामि नवपूजां करिष्ये ॐ वामायै नमः ज्येष्ठायै नमः रौद्रै नमः काल्यै नमः करविकलिन्यै नमः बलविकलिन्यै नमः बलप्रमथिन्यै नमः मनोन्मन्यै नमः नवशक्तिपूजां समर्पयामि ॐ नमो भगवते सर्वभूतात्मने सकलगुणशक्तियुक्ताय योगाय योगपद्मपीठात्मने नमः सुवर्णपीठं कल्पयामि स्वात्मनमस्तवचं शुद्धं त्वामद्य परमेश्वर अरण्यामिव हव्यासं मूर्त्यामावाहयाम्यहम् ॐ भूर्भुवस्वरों सशक्तिसाङ्गसायुधवाहन सपरिवार सर्वालङ्कारभूषित साम्ब सदाशिवमूर्तये नमः ॐ भूर्भुवस्वरों आवाहयामि आवाहितो भव संस्थापितो भव सन्निहितो भव निरुद्धो भव अवन्दितो भव प्रतीगणो भव व्याप्तो भव सुप्रसन्नवरदो भव क्षमस्वासान्निध्यं गुरु ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् यमर्घ्यमिदमर्घ्यम् वामदेव ऋषिः पुंतिश्छन्दः सदाशिवरुद्रो देवता बिभ्रद्दोर्भिकुठारं मृगभजवरो सुप्रसन्नो महेशः नानालङ्कारदीप्तं सरसयो व्याघ्रधर्मात्मासाः तेजो मुक्तापरागामृतरसकलिता विप्रभः पञ्चवक्त्रः रक्षः कोटीनकोटिघटितधुरितोच्चिष्करोत्तुङ्गमौलिः लं पृथिव्यात्मनेव गन्धमुप्यामि आकाशात्मनेव पुष्पमुप्यामि वायुवात्मनेव रूपमुप्यामि धममृतात्मनेव नैवेद्यमुप्यामि संसोपात्मनेव ताम्बूलं समर्पयामि गन्धार्घं चोपचारे सम्पूज्य सकलाराधने स्वर्तमस्तु द्वादशापूजां करिष्ये महादेवाय नमः महेश्वराय नमः शङ्कराय नमः वृषभध्वजाय नमः कृत्तिवासने नमः कामाङ्कनाशनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीपतये नमः रुद्राय नमः शिवाय नमः द्वादशापूजां समर्पयामि ॐ महागणाधीश्वराय नमः श्रीसंसदाय नमः ध्यानावाहनं पाद्यम् अर्घ्यम् आगमस्नानमस्तं धूपमाघ्रापयामि वनस्पतिर्गन्धाढ्यो धूपौत्तवः आघ्रेयस्त्रिवदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि साध्यं परिवर्तनयुक्तं वन्ध्यना ज्योतिषं मया दीपं ग्रहाणदेवेशा त्रैलोक्यमिदावः बुद्धि पुष्पनादेवोऽभ्यन्नरतमव रोगष्टमह्यमावः जीवनं च दिशो दिशा दीपं दर्शयामि नैवेद्यार्थे विश्वामित्रऋषिः गायत्री छन्दस्सहिता देवता तत्सग्रवरेण्यं भर्गो देवश्रीमेधि योजो प्रवृजात् ठम्मवर्ती भव सत्यं त्वत्तेरपरिषञ्चामि साम्बसदाशिवरुद्राय नमः श्रीमन्महागणाधीश्वराय लाजगुडं च आलिखेतमहानैवेद्यन्नैवेद्यामि तत्सदमृतमस्तु अमृतोपस्तनमसि स्वाहा ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ ज्ञानाय स्वाहा ॐ दानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे स्वाहा कृपया विरक्षितां मध्ये मध्ये अमृतवाक्यं समर्पयामि साम्बसदाशिवरुद्राय नमः श्रीमन्महागणाधीश्वराय नमः समर्पिता नारिकेलखण्डं च लाजगुडं च महानैवेद्यं विसर्जयामि तृप्तिरस्तु कुम्भोदरान्मत्रस्तु विघ्नेश्वराय नमः तृप्तिरस्तु सकलाराधनैश्वर्तितमस्तु अधिकपुण्यफलप्राप्त्यर्थे वेदोक्तमङ्गलनीराजने ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय नमः भवे भवेनाति भवे भवस्व
ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिश्रीरसादनं श्रीविघ्नेश्वराय नमः। ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः। राजाधिराजाय प्रसह्यदाकिने नमो भजम्बी श्रवणाय कुम्भे समे कामां कामकामाय मह्यं कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः। पर्याप्त्यानन्तराजाय सर्वस्तोमोदरात्रोत्तमहद्भवति सर्वस्याप्ति सर्वस्य जित्ति सर्वमेव तेनाप्नोति सर्वं जगति यो वेदादोस्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रगतवेदस्य परः स महेश्वरः। साम्बसदाशिवमुत्रे महाकालीश्वरः वेदोक्तमण्डपुष्पाञ्जलिं समर्पयामि तानि कार्यपापानि निर्मान्तकृतानि पापोऽहं पापग्मात्मं पापात्मा बहुभात्महिमां प्रभजादेव शरणागतवत्सला प्रदक्षिणनमस्कारादि सर्वोपचारपूजां समर्पयामि पश्चात् प्रसन्नपूजां करिष्ये। महादेवाय नमः, महेश्वराय नमः, शङ्कराय नमः, वृषभध्वजाय नमः, कृत्तिवासने नमः, कामाङ्गनाशाय नमः, देवदेवेशाय नमः, श्रीकण्ठाय नमः, हराय नमः, पार्वतीपतये नमः, रुद्राय नमः, शिवाय नमः। प्रसन्नपूजां समर्पयामि प्रसन्नार्घ्यं समर्पयामि। सुमुखाय नमः, एकदन्ताय नमः, कपिलाय नमः, गजकर्णकाय नमः, लम्बोदराय नमः, विकटाय नमः, विघ्नराजाय नमः, गणाधिपाय नमः, धूम्रकेतवे नमः, गणाध्यक्षाय नमः, बालचन्द्राय नमः, गजाननाय नमः, महागणपतये नमः। प्रसन्नपूजां समर्पयामि। यस्य स्तुत्याद्रामुक्त्या पूजा यज्ञक्रियादिषु दूरं पूर्णतां जाति सद्यो वन्दे तमच्युताम्। अनेन इतः पूर्वं प्राणबुद्धिरेह तन्माधिकारतः जाग्रत्स्वप्रभवत्वस्थासु मनसा वाचा कर्मणा स्ताभ्यां पद्भ्यामुदरेण स्मृतं यत् कृतं यत् दत्तं यदुक्तं यदा कृतं तत्सर्वं ब्रह्मार्पणं भवतु। कायेन वाचा रथेन्द्रियेण वा ध्यात्मना वा प्रकृते स्वभावात् करोमि यत्सकलं परस्मै सदाशिवाय समर्पयामि। अनेन मङ्गलशिवाराधनकर्मणा श्रीपरमेश्वरः प्रीयताम् तत्सद्ब्रह्मार्पणं भवतु। स्वस्ति श्रद्धां मेधां यशः प्रज्ञां विद्यां बुद्धिं श्रीमलं आयुष्यं धीरमारोग्यं देहि मे परमेश्वर। ॐ इडादेवहोर्मरुयज्जनेर्बृहस्पतिरुक्था वदानिषगं सृषद्विश्वे देवासु उक्तवाचः पृथिवीपादन्वामाहिकं सेर्वधुवनिष्ये वधुधनिष्ये मधुभक्षा विवधुवदिष्या विवधुवतीं देवेभ्यो वाचबुद्ध्यासकं शुश्रूषेण्या मनुष्येभ्यस्तं वा देवा अवन्तु शोभाजी पितरोर्वदन्तु। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।